ॐ श्री आदित्यहृदयस्तोत्रम्। ॐ अस्य आदित्यहृदयस्तोत्र अगस्त्यऋषि अनुष्टुप् छन्दः। आदित्यहृदयभूतो भगवान् ब्रह्मा देवता निरस्ताशेषविघ्नतया ब्रह्मविद्यासिद्धो सर्वत्र जयसिद्धो च विनियोगः। ॐ ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याववेदामगस्तो भगवास्तदा राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वा नरीं वत्स समरे विजयिष्यसे आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यं मक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्वं विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेष तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभिस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यंपतिः पितरो वत्सवः साध्या अश्विनो मरुतो मनुः वायुर्वह्निः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभिस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्षि सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डकोऽंशुभान् हिरण्यगर्भः शिशिरः तप्नो हस्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋगयजुसामपारगः धनविष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपे मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वोद्भवः नक्षत्रग्रहताराणां मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय सूरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः
तप्तचामीकराभाय हरये विश्वकर्मिणे नमस्तमोविघ्ननाय रुचये लोकसाक्षिणे नाशयत्यैष वैभूतं तमेव सृजति प्रभुः पायत्यैष तपत्यैष वर्षत्यैष गभिस्तिभिः एष सप्तेषु जाग्रते भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः एनमापत्सु कित्सेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजयस्वैनमैकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु परिविजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा ततो गस्तो जगाम स यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्यं जपत्वेदं परं हर्षमवाप्नुवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्यं हृष्टात्मा जयार्थं समुपागमत् सर्वयत्नेन महता व्रततस्य वधे भवत् ॐ अथर्वन्दवन्दनिरीक्ष्य रामं मुदितमनः परमं प्रहिष्यमाणः निशिचरपतिसंशयं विदित्वा सुरगणमध्यगतो वचस्वरेतिः ॐ श्री आदित्यदेव चरणार्पणमस्तु।